अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टुप्छन्दः बुधो देवता बुधप्रीत्यर्थं जपे विनियोगः। बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशो दयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानीज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधः सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। इति श्रीपद्मपुराणे बुधपञ्चविंशतिनामस्तोत्रं